शैलाधिप एव दैवतं नः वृषभाद्रीश्वर एव दैवतं नः मणिशैलाधिप एव दैवतं नः भगवान् वेङ्कट एव दैवतं नः श्री श्रीनिवासः परदैवतं नः श्री श्रीनिवासः परमन्धरं नः श्री श्रीनिवासः कुलदैवतं नः श्री श्रीनिवासः परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदय सरसिने भूतकारुण्यलक्ष्मीः खड्वाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः त्वयितु विजयतां सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमादीधाच्छोभामानं महीयते धान्यं धनं वशं बहुपुत्रलाभं शतं वत्सरं दीर्घमायुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् शतमानं भवति शतायुः पुरुषः शतेन्द्रिय